हरि ओम। रामं रामानुजं सीतां भरतं भरतानुजं सुग्रीवं वायुसूनुंच प्रणमामि पुनः पुनः। देहि सौभाग्यमारोग्यं देहि मे परमं सुखं रूपं देहि जयं देहि यशो देहि दुसो जहि। उपस्थिताः समेपि श्रोतारः विद्वांसः। अद्य अहं पुनः वाक्यपदीयस्य ब्रह्मकाण्डं पाठयितुं भवतां समेषां पुरतः उपस्थितोऽस्मि। तत्र यत् प्रकरणं प्रचलति, क्रमप्राप्ता या कारिका विद्यते सा च कारिकास्ति प्राक् संज्ञाभिसंबन्धात् संज्ञारूपपदार्थिका षष्ठ्याश्च प्रथमायाश्च निमित्तत्वाय कल्पते। अनया कारिकया माध्यमेन भर्तृहरिः इदं प्रतिपादयितुमिच्छति यत् संकेतग्रहात् पूर्वं संज्ञाबोधकं पदं स्वरूपबोधकम् एव भवति। संकेतग्रहानन्तरं संज्ञिनं बोधयति संज्ञाबोधकं पदमिति। मात्र केवलम् इदमेव प्रतिपादयितुमिच्छति। पुनः इदं वाक्यं कथयामि यत् व्याकरणशास्त्रे संज्ञाबोधकानि यानि पदानि सन्ति तेषां संज्ञाबोधकानां पदानां कस्मिंश्चिदर्थे संकेतः कृतः वर्तते। तत्र संकेतग्रहात् पूर्वं संज्ञाबोधकं पदं स्वरूपार्थपरं स्वरूपबोधकं, संकेतग्रहानन्तरं तु संज्ञिनं बोधयति। एतद् विषये एव प्रमाणं वक्तव्यं वर्तते। अतः पूर्वपक्षम् उपस्थाप्य प्रमाणं ददाति षष्ठ्याश्च प्रथमायाश्च इति। तत्र कारिकायाः अन्वयः वर्तते संज्ञिना अभिसंबंधात् प्राक् संज्ञारूपपदार्थिका षष्ठ्याश्च प्रथमायाश्च निमित्तत्वाय कल्प्यते। संज्ञिना अभिसंबंधात् प्राक् वृद्धिरादैचिति सूत्रं वर्तते। सूत्रमिदं संज्ञाबोधकं सूत्रमस्ति। सर्वे जानन्ति यत् वृद्धि संज्ञां करोति इदं सूत्रम्। एतद् सूत्रे संज्ञाबोधकं पदं विद्यते वृद्धिरिति पदं, संज्ञिबोधकं पदं विद्यते आदैचिति पदं। पाणिनिना वृद्धिपदम् आदैच रूपे अर्थे संकेतितः। अतः व्याकरणशास्त्रे वृद्धिपदं या व्याकरणशास्त्रे वृद्धिपदेन आदैच रूपार्थस्य बोधः जायते। किन्तु यावत् कालं संकेतः नासीत् वृद्धिपदस्य आदैच पदार्थेन सह, यावत् कालं संकेतग्रहः नासीत्, संकेतज्ञानं नासीत्, अस्मादृशानां जनानां संकेतज्ञानं नासीत्, तदानीन्तनकाले तत् संज्ञाबोधकं वृद्धिपदं स्वरूपपरमेव स्वरूपबोधकमेव। तो संज्ञिना आदैच इति संज्ञिना संज्ञिबोधकेन पदेन आदैच इति पदस्य ग्रहणं। संज्ञिना अर्थात आदैच इत्यनेन सह अभिसंबंधात् प्राक्। अभिसंबंधात् प्राक् अर्थात शब्दार्थयोः मध्ये यः बोध्यबोधक भावरूपः संबंधः, तत् संबंध कल्पनात् प्राक्, तत् संबंध कल्पनात् पूर्वं वृद्ध्यादि संज्ञायाः वृद्ध्यादि पदस्य वा
पूर्वं संकेत बोधन काले संज्ञा वृद्ध्यादि पदम रूप पदार्थिका रूपम एव पदार्थः यस्याह सा रूप पदार्थिका। रूप पदार्थिका इति पदे समासः विद्यते। रूपमेव पदार्थः यस्याह सा रूप पदार्थिका, अर्थात रूपमेव पदार्थः यस्याह संज्ञायाः सा संज्ञा रूप पदार्थिका। वृद्धि संज्ञा रूप पदार्थिका अर्थात स्वरूप बोधकमेव वृद्धि पदम। यावत् यदा च अर्थांतरे संग विशेषे संकेत बोधनम न कृतं तावत् स्वरूपेण अर्थेन अर्थवती अर्थात प्रातिपदिक संज्ञा भवति। किंतु यदा संकेतग्रहः भवति तदा वृद्धिपदम् आदौ च रूपार्थस्य बोधकं भवति। एवं सति एकमेव वृद्धिपदम् आन्पूर्व्यः अपि बोधकम् अथ च संगिनम अपि बोधयति। अत्र प्रमाणं किमस्ति? यद् संकेतग्रहात् प्राक् संज्ञाबोधकं पदं स्वरूपपरं संकेतग्रहानन्तरं संज्ञाबोधकं पदम् अर्थपरम् इत्यत्र प्रमाणं किमस्ति? तत्र प्रमाणं कृतं वर्तते षष्ठ्याश्च प्रथमायाश्च अर्थात प्रथमा कास्ति? प्रथमास्ति विभक्तिः। संज्ञा बोधकेभ्यः पदेभ्यः प्रथमा विभक्तिः दृश्यते। संज्ञा बोधकेभ्यः पदेभ्यः प्रथमा विभक्तेः विधानं जातं साधुत्वाय अथ च कदाचित् षष्ठी विभक्तेरपि विधानं षष्ठी विभक्तिरपि दृश्यते। तत्र प्रथमायाश्च इति पदं यत् प्रथमा विभक्तिबोधनं करोति या प्रथमा विभक्तिबोधनं कारयति तद् प्रथमा पदम् अस्मिन् अर्थे एव प्रमाणं यद् स्वरूप परमेव। यतो हि अर्थवान यत् पदं तस्यैव प्रातिपदिक संज्ञा भवति व्याकरण शास्त्रे। यदि संकेतग्रहात् पूर्वं स्वरूपार्थ बोधकं न स्यात् स्वरूपार्थ परम न स्यात् तदा अर्थवत्वमेव न स्यात्। अर्थवत्वाभावात् वृद्ध्यादि पदस्य प्रातिपदिक संज्ञा न स्यात्। प्रातिपदिकत्वाभावाच्च सुबादि विभक्तीनाम् अभावेन असाधुत्वमेव स्यात्। न केवला प्रकृतिः प्रयोक्तव्या नापि केवलः प्रत्ययः इत्यादि भाष्य प्रामाण्यात् प्रकृति प्रत्यय विशिष्ट समुदायः एव लोके अर्थबोधनाय साधुत्वं भजति। मात्र प्रत्ययः लोके अर्थबोधनाय साधुत्वं न भजति। केवला प्रकृतिः लोके अर्थबोधनाय साधुत्वं वा न भजति इति। एवं रीत्या वृद्धिपदस्य साधुत्व संपादनाय अवश्यमेव विभक्तीनाम् उत्पत्तिः कर्तव्या। सा च विभक्तिः अर्थवन्तं पदम अपेक्षते। यतो हि अर्थवतः पदस्यैव प्रातिपदिक संज्ञा भवति। स च अर्थः कः भवितुमर्हति? तर्हि संकेतग्रहात् पूर्वम् आन्पूर्विरूपः अर्थः स्वरूप अर्थः एव भवितुमर्हति। संकेतग्रहानन्तरं तु यस्मिन् अर्थे संकेतः तदर्थस्य प्रतीतिः भविष्यति। उक्तमपि
अविधा लक्षण प्रसंगे साक्षात संकेतितः अर्थः यो विधत्ते सवाचकः। तो साक्षात संकेतितः अर्थः यह अभिधत्ते सह वाचकः तत्र यस्मिन् अर्थे संकेतः किंतु संकेतग्रहात् पूर्वं तदेव तत्पदं कस्य बोधकम्। यदा संकेतज्ञानं जातं संकेतग्रहः जातः केनचित् आचार्येण संकेतः कृतः तदा तु तेन पदेन यस्मिन् अर्थे संकेतः तदर्थस्य बोधः। किंतु यावत् संकेतग्रहः नास्ति यावत् केनचित् आचार्येण संकेतः न कृतः तावत् तत्पदं कस्य अर्थस्य बोधकः। तदा इदमेव वक्तव्यं यद तदानीन्तन काले तत्पदं स्वरूप बोधकमेव भवति। अपि च तो प्रथमा विभक्त्युत्पत्ति ही अस्मिन् अर्थे प्रमाणं यद स्वरूप बोधकं भवति। संकेतग्रहात् प्राक् संज्ञा बोधकं पदं स्वरूप परमिति एतदर्थे प्रमाणं प्रथमा विभक्ति विधानं प्रथमा विभक्तेः उत्पत्तिरिति। षष्ठ्याश्च षष्ठी विभक्ति कदा भवति तत्र इदन्तु अयन्तु सिद्धान्तितः वर्तते यद संबंधेषु यह भेद संबंधः कश्चन अपि भवितुमर्हति किंतु भेद संबंधे एव षष्ठी भवति भेदे एव षष्ठी भवति अभेदे षष्ठी न भवति। यदा कस्यचित् पदस्य कस्मिन् अर्थे संकेतः जातः तस्य संकेतस्य ज्ञानमपि जातं तदा तेन पदेन तस्य अर्थस्य बोधः। अतः तत्र शब्दार्थयोः मध्ये भेदः गतदिवसेऽपि अहम् उक्तवान् अस्मि यत् शब्दः श्रवणेन्द्रियजन्यज्ञानविषयः अर्थश्च चक्षुरेन्द्रियजन्यज्ञानविषयः एवं रीत्या शब्दार्थयोः भिन्नेन्द्रियज्ञानविषयत्वात् शब्दार्थयोः मध्ये भेदः। एवं सति यदा भेदः भवति अर्थात संकेतितार्थस्य ज्ञानं भवति संकेतितार्थस्य बोधः भवति तदा भेद संबंध प्रतिपादनाय षष्ठी विभक्तिरपि भवति। यथा उयः प्रगृह्यं सूत्रमस्ति उयः इति सूत्रमस्ति उयः स्थाने जायमानः यः उ आदेशः अनुनासिक विशिष्टः उ आदेशः तस्य प्रगृह्य संज्ञा भवति। तदर्थं वाक्यं कल्पितं वर्तते उयः प्रगृह्यमिति। प्रगृह्यमिति संज्ञाबोधकं पदम् उय इति उयित्यस्यैव प्रगृह्य संज्ञा। अतः तत्र भेदः आगतः संकेतग्रहानन्तरं तस्य अर्थः यस्मिन् अर्थे संकेतः तस्य बोधः। अतः उयः प्रगृह्यमित्यत्र उयः इत्यत्र षष्ठी विभक्तिः आगता भवति। इदानीं यदि अयं सिद्धान्तः आगतः यत् संकेतग्रहात् पूर्वं स्वरूपपरं संकेतग्रहानन्तरं यस्मिन् अर्थे संकेतः तदर्थस्य बोधकं यतः शब्दार्थयोः मध्ये भेदः अतः भेदे षष्ठी विभक्तिः भवति। यदि एवम् उच्यते तदा वृद्धिरादैच्य इत्यत्र वृद्धिरादैच्य इत्यस्य असंगतिः। यतोहि आदैचिति संज्ञिबोधकं पदं वृद्धिरपि संज्ञिबोधकं वृद्धिपदं तु संज्ञाबोधकम्। अत्र संज्ञासंज्ञिनोः समानाधिकरण्यं दृश्यते। संज्ञासंज्ञिनोः प्रथमान्तत्वं दृश्यते। कथं न अत्र षष्ठी विभक्तिः इत्यत्र भवति एकः प्रश्नः। तत्र पक्षद्वयमत्र वर्तते।
संज्ञा संज्ञा संगिनोः मध्ये भेद विवक्षा पक्षः इत्येकः पक्षः, संज्ञा संगिनोः अभेद विवक्षा पक्षः इति अभेद विवक्षा रूपः द्वितीयः पक्षः इति। यदा संज्ञा संगिनोः मध्ये अभेद पक्षः तदा अभेद विवक्षायां संज्ञा शब्दात् संज्ञ शब्दाच्च उभयस्मात् स्वरूपेण अर्थवत्वात् प्रातिपदिकत्वेन प्रथमायाः एव भवति निमित्तं कारणं, प्रथमायाः एव निमित्तं कारणं भवति संज्ञाबोधकं पदं संज्ञिबोधकं च पदम् अभेद विवक्षायाम्। एवमेव संज्ञा शब्दः प्राक् स्वरूपम अविधाय एव अर्थांतरस्य यदा अर्थांतरेण संकेत रूप संबंध ग्रहे जाते सति यदा अर्थांतरं बोधयति, अर्थांतरेण संबंध ग्रहात् प्राक् यदि संज्ञा शब्दः स्वरूपं न बोधयेत चेत् तदा यथा हम उक्तवान् अस्मि यदा अर्थवत्वाभावात् प्रातिपदिक संज्ञा न स्यादिति। भेद विवक्षा पक्षे तु षष्ठी विभक्ति भवति यथा उयः प्रक्रियमिति। अत्र इदं तात्पर्यं बोध्यं यद् संज्ञा शब्दस्य अविधेयद्वयं भवति। कुत्रापि संज्ञा शब्दस्य अविधेयद्वयं भवति। एकं श्रोत्रग्राह्यं प्रथमं स्वकीयं रूपं श्रोत्रग्राह्य, यथा कश्चन जनः कथयति गौः इति, गौरिति शब्दस्य उच्चारणं कृतं, तत्र सर्वप्रथमं गौरिति शब्दः अपि शासनादिमान् पिण्डे अर्थे यद्यपि संकेतितः वर्तते, किन्तु सर्वप्रथमं वर्णसमुदायस्यैव श्रवणं भवति, सर्वप्रथमं शब्दस्यैव श्रवणं भवति। अतः शब्दस्य संज्ञा शब्दस्य प्रथमं रूपमस्ति, प्रथमं स्वरूपमस्ति श्रोत्रग्राह्यं। द्वितीयं च तदतिरिक्तं स्वरूपं विद्यते चक्षुरादिग्राह्यं बाह्यमिति। चक्षुरादिग्राह्यं बाह्यं रूपं भवति शब्द कस्यापि संज्ञा शब्दस्य। एकं श्रोत्रग्राह्यं प्रथमं स्वकीयं स्वरूपं, द्वितीयं च तदतिरिक्तं चक्षुरादिग्राह्यं बाह्यं च तत्स्वरूपम् इति द्वितीयं स्वरूपं भवति संज्ञा शब्दस्य। उभयोः मध्ये संकेतग्रह काले, उभयोः मध्ये रूपद्वय मध्ये अविधेयद्वय मध्ये वा संकेतग्रह काले संज्ञा शब्दः संज्ञा शास्त्रे स्वरूपार्थकः भवति। तत्रैव प्रमाणमस्ति तत्रैव प्रमाणमस्ति विभक्त्युत्पत्तिः। संकेतग्रहात् प्राक् संज्ञा शब्दः न हि संज्ञिनं बोधयितुं क्षमः न हि संज्ञिनं बोधयितुं समर्थः। संकेतग्रहात् प्राक् कश्चन अपि संज्ञा शब्दः संज्ञिनं बोधयितुं न समर्थः। एवं सति कारणं संकेतग्रहाभावात्। यतोहि कस्यापि अर्थस्य केनापि पदेन ज्ञानं बोधः कदा भवति, यदा संकेतग्रहः भवति, ग्रहो नाम ज्ञानं, यदा संकेतस्य ज्ञानं भवति। एवं सति अस्यां स्थितौ वा यदि स्वरूपं न बोधयेत संज्ञा शब्दः तर्हि अर्थवत्वाभावेन प्रातिपदिकत्वाभावात् प्रथमा विभक्तिर्न स्यात्। एतावता तत्रैव उक्तं कारिकायां प्रथमायाश्च इति। एतावता अवश्यमेव इदं स्वीकर्तव्यं यद् संकेतग्रहात् प्राक् संज्ञा शब्दः स्वरूपपरः, संज्ञा शब्दः संज्ञाबोधकं पदं स्वरूपबोधकं भवतीति। आनुपूर्वी रूपमर्थमादाय तस्य स्वकीयानुपूर्वी
तदानुपूर्वी रूपमर्थमादाय ताम आनुपूर्वी रूपमर्थमादाय प्रातिपदिक संज्ञा भवति इत्यत्र प्रमाणमपि वर्तते। घोषोरोद्धौ अभ्यास लोपश्चैति सूत्रे अस्य सूत्रस्य यद् व्याख्यानं कृतं भगवता भाष्यकारेण तद् व्याख्यानेन इदं प्रतीयते इदञ्च निश्चितं भवति यद् आनुपूर्वीरूपमर्थमादायपि प्रातिपदिक संज्ञा भवति। एवं सति वृद्धिरादैच इत्यादौ वृद्ध्यादि शब्दात् विभक्ति दर्शनमेव वृद्धिरादैच इत्यादौ वृद्धिपदात् विभक्ति दर्शनमेव तस्य वृद्धि संज्ञाबोधकस्य पदस्य स्वरूपार्थकत्वे प्रमाणं भवति। तदेव कथितं कारिकायां प्रथमायाश्चैति। द्वितीयार्थः भवति तस्य बाह्यः व्यक्त्यादिः संगी संकेतग्रहानन्तरं बोध्यते। यदा बाह्यः अर्थः बोध्यते तदा स्वरूपार्थः तस्मिन् उपसर्जनीभूतः प्रकारतया गम्यते, प्रकारतया भासते। कश्चनपि शब्दः यदा बाह्यार्थं बोधयति तदानीन्तनकाले बाह्यार्थबोधकाले अर्थात संकेतग्रहानन्तरं यदा केनचित् शब्देन बाह्यार्थस्य बोधः तदानीन्तनकाले तच्छब्दनिष्ठं यद् स्वरूपं स्वरूपार्थवत्तञ्च अथवा स्वरूपबोधकः यः अर्थः सः अर्थः प्रकारः भवति। सः अर्थः विशेषणं वा भवति बाह्यार्थे इति। अतः अवश्यमेव व्याकरणशास्त्रे संज्ञाबोधकानि पदानि स्वरूपपराणि भवन्ति इति अवश्यमेव स्वीकर्तव्यम्। अथ च संज्ञासंज्ञिनोः विषये पक्षद्वयमपि स्वीकर्तव्यम्। एकः पक्षः भेदविवक्षा पक्षः, अपरश्च पक्षः अभेदविवक्षा पक्षः। यदा अभेदविवक्षा पक्षः तदा संज्ञासंज्ञिनोः समानविभक्तिकत्वं दृश्यते, संज्ञासंज्ञिनोः समानाधिकरण्यं दृश्यते। यदा च संज्ञासंज्ञिनोः भेदविवक्षः तदा संज्ञिशब्दात् षष्ठी विभक्तिः, संज्ञाशब्दात् तु प्रथमायाः षष्ठी च उभयमपि विभक्तिर्भवति। यथा ऊयः प्रगृह्यमिति अत्र हि षष्ठी विभक्तिः इति। इदमेव तात्पर्यं विद्यते अस्याः कारिकायाः। तत्र संज्ञासंज्ञिनोः भेदाभेदविवक्षा भेदेन संज्ञासंज्ञिनोः मध्ये भेदविवक्षा पक्षः अभेदविवक्षा पक्षः इति कारणं पक्षा भवति इत्यत्र कारणं प्रतिपादितं। षष्ठी विभक्तिः प्रथमा विभक्त्योः च उपपत्तिः। तत्रिदानीं स्थलं प्रयोगस्थलं भेदं वा उपपादयति प्रतिपादयति यद तत्र अर्थवत्वात् प्रथमा संज्ञा शब्दात् विधीयते। तत्र अर्थवत्वात् प्रथमा संज्ञा शब्दात् विधीयते। अस्येति व्यतिरेकश्च तदर्थादेव जायते। तत्र अस्याः कारिकायाः अन्वयः वर्तते। तत्र प्रथमा अर्थवत्वात् संज्ञा शब्दात् विधीयते। अस्य इति व्यतिरेकः च तदर्थाद् एव जायते। तत्र अर्थात् तयोः षष्ठी प्रथमयोर्मध्ये प्रथमा विभक्तिः अर्थवत्वात् स्वरूपेण अर्थवतः संज्ञा शब्दात् आदैच स्वरूपबोधकात् आदैच शब्दात् संज्ञा शब्दात् अर्थात
संगी बोधात प्राक संज्ञा शब्दात किम भवति संज्ञा स्वरूप बोधकत्वाद वृद्धि शब्दाच्च प्रथमा विभक्ति विधीयते। एवमेव सोयम इति संज्ञा संगिनो अभेद कल्पे आदैचिति पदेपि प्रथमा विभक्ति ही भवतीति। अस्य व्यतिरेकश्च तदर्थादेव जायते। अस्यायं वाचकः यदा शब्दार्थयोः भेदः कल्पते अस्यायं वाचकः इति लोकव्यवहारः इति शब्दार्थयोः यदा भेदः कल्प्यते तदा संज्ञा शब्दस्य संकेत विषयात् अर्थात् उयः इत्यादि संज्ञा शब्दात् एव षष्ठी विभक्ति प्रगृह संज्ञा शब्दात् तु प्रथमा केवलं प्रथमा विभक्ति जायते उयः प्रगृह्यमिति। अस्याः कारिकायाः महद् रहस्यं विद्यते। तत्र सः विषयः अथ च यद् रहस्यमस्ति तत्तु यद्यपि अग्रिमा या कारिका विद्यते तदनन्तरं वा कारिका विद्यते तासु कारिकासु सः विषयः आगतः वर्तते। तथापि अस्ति किंचित् वैलक्षण्यम् अस्याः कारिकायाः। अतः एतद् कारिका विषये भर्तृहरेः यः अभिमतिः ताम् इदानीम् अहम् उपस्थापयामि। भवन्तः सर्वे जानन्ति यद् गौर्वाहिकः इति वाक्यप्रयोगः भवति। गौर्वाहिकः इत्यादौ गोवाहिकयोः मध्ये भेदः प्रत्यक्षतया दृश्यते, प्रत्यक्षत्वेन दृश्यते भेदः। गोपदेन शासनादिमान् पिण्डस्य बोधः, वाहिकपदेन तस्य सेवकः अथवा वाहिकः गोचारकः कश्चन भवति तस्य ग्रहणं भवति। अर्थात् वाहिकः मनुष्यः, गौरिति पशुः, उभयोर्भेदः लोकप्रसिद्धः। तथापि गवा भिन्नः वाहिकः इति बोधः प्रायः सर्वैः स्वीक्रियते। यदि गोवाहिकयोः मध्ये प्रत्यक्षभेदः कृतः वर्तते, प्रत्यक्षभेदः अनुभूयते, तदा कथं गवा भिन्नः वाहिकः इति बोधः? तत्र कारणमिदमेव वर्तते यद् उभयोः मध्ये यः भेदः तत् प्रत्यक्षभेदं परित्यज्य प्रत्यक्षभेदम् अपाकृत्य वाहिके गोस्वरूपताम् आरोप्य सोयम इति अध्यारोपेण तयोः तादात्म्यं मत्वा अभिन्नार्थकत्वात् उभयत्र गोशब्दादपि वाहिकशब्दादपि प्रथमा विभक्तेः विधानं भवति। अस्ति भेदः गोवाहिकयोर्मध्ये, किन्तु गोनिष्ठः यः धर्मः जाड्यत्वमान्दत्वादि धर्मः तेषां धर्माणाम् आरोपः वाहिके भवति। अतः प्रत्यक्ष भेदम् अपाकृत्य गोस्वरूपताम् अध्यारोपं कृत्वा सोयमित् यथा सोयम देवदत्तः तद्वदेव सोयमिति अभेदाध्यारोपेणैव तयोः गोवाहिकयोः मध्ये तादात्म्यं मत्वा एव अभिन्नार्थकत्वं भवति, अभिन्नार्थकत्वं प्रतिपादनं भवति।
अतः उभयत्र समान विभक्ति गो शब्दादपि वाहिक शब्दादपि अतः गवा भिन्नः वाहिकः इति बोधः। एवमेव इदं तु शास्त्रीयम् उदाहरणं गौर्वाहिकः इति। लोकेपि जातकस्य नामकरणस्थले अविधान अविधेयस्य जातकस्य अविधान अविधेय अविधानात् अविधेयस्य जातकस्य प्रत्यक्षम यत् भेद प्रत्यक्षात्मकं यत् प्रत्यक्षात्मकः यः भेदः तं भेदं दूरीकृत्य जातके पिंड विशेषे अविधान स्वरूपम आरोप्य अयम देवदत्तः इत्यादि अविधान विधेययोः अभेदाध्यारोपेण तयोः तादात्म्य लक्षणं संकेत रूपम संबंधम गृहीत्वा एकार्थकत्वात् समान विभक्तेः विधानं तत्रापि भवति। अतः देवदत्ता भिन्नो अयं पिंडः इत्यादि बोधः लोकेपि भवति। पुनः पुनः अहम् एकं वाक्यं कथयामि यद् शब्दः श्रवणेन्द्रियजन्य ज्ञान विषयः भवति, अर्थश्च चक्षुरेन्द्रियजन्य ज्ञान विषयः भवति। उभयोः भिन्नेन्द्रियग्राह्यत्वात् उभयोर्मध्ये भेदः देवदत्तः शब्दः वर्तते। तत्पदबोध्यः मासपिंड विशेषः अर्थः उभयोर्मध्ये भेदः। यदा भेदः भवति तदा भेदे षष्ठी विभक्तिर्भविष्यति, षष्ठी विभक्तिरेव भविष्यति। अतः अत्र देवदत्तस्य पिंडः अत्र षष्ठी विभक्तिः भवितव्या, तथापि अयं देवदत्तः इति व्यवहारः तत्र कारणमिदमेव यद् उभयोः यः भेदः तं भेदं दूरीकृत्य अभेदस्य आरोपं कृत्वा समान विभक्तिकत्वस्य उपपादनं भवति। तदा एव अयं व्यवहारः अयं देवदत्तः इति। देवदत्त अभिन्नः अयं पिंडः इति। तादृशी एव स्थितिः वृद्धिरादैच् इत्यस्मिन् सूत्रे व्याकरणे विद्यते। संज्ञा संगिनोर्मध्ये भेदः सिद्धः यतो हि संगी अर्थः भवति, संज्ञा च तदर्थस्य वाचकं पदं भवति। तो पद पदार्थयोः मध्ये भेदः प्रत्यक्षेन्द्रिय भिन्नेन्द्रिय ग्राहकत्वात्, किंतु शब्दार्थयोः मध्ये यः भेदः तं भेदम् अपाकृत्य संगिनी संज्ञा स्वरूपस्य या संज्ञा स्वरूपताम् अध्यस्य आरोपं कृत्वा सोयम् इति अभेदारोपे तादात्म्य लक्षणं तयोः संकेत संबंधं नियम्य स्वरूपेण अर्थवत्वात् समान विभक्तेः उभयोः पदयोः भवति। संगी शब्दादपि संज्ञा शब्दादपि यावत् संज्ञा संगिनोः मध्ये अभेदः न कल्प्यते, यावत् संज्ञा संगिनोः मध्ये अभेद विवक्षा पक्षः न स्वीक्रियते, तावत् संज्ञा संगिनोः उभयोः पदयोः एकस्याः एव विभक्तेः विधानं न कदापि भवितुमर्हति। अतः अवश्यमेव निश्चप्रचमेव अयमेकः पक्षः स्वीकर्तव्यः यद् संज्ञा संगिनोः मध्ये अभेदः। भाष्यकारेणापि उक्तम् एकस्मिन् प्रसंगे यद् इतरेतराध्यास मूलकं तादात्म्यम्, इतरेतराध्यास मूलकं
सो तत्रापि उदाहरणं दत्तं सोऽयं देवदत्तः इति। तो इतरेतराध्यासमूलकं तादात्म्यं शब्दार्थयोः मध्ये शब्दार्थयोः ग्राहक शब्दार्थसम्बन्धयोः शब्दार्थसम्बन्धस्य ग्राहकः या ग्राहकं भवति तादात्म्यम् इतरेतराध्यासमूलकम्। तो इतरेतराध्यासमूलकं तादात्म्यं शब्दार्थसम्बन्धयोः ग्राहकम् इत्यस्य किं तात्पर्यम्? इदमेव तात्पर्यं यद् शब्दार्थयोः मध्ये यः भेदः वर्तते, भेदः सिद्धः, भिन्नेन्द्रियग्राहकत्वात् पुनः पुनः अहं कथयामि। सिद्धः भेदः, सिद्धस्यापि भेदस्य अपाकृत्य दूरीकृत्य या सिद्धमपि भेदं दूरीकृत्य अभेदमारोप्य उभयोः समान विभक्तिकत्वं कल्पनीयम्। अतएव आदैच पदाभिन्नं वृद्धिपदमिति, आदैच पद अभिन्नं वृद्धिपदमिति बोधा। एवमेव लोके यथा अस्य पिण्डस्य अभिधानं देवदत्तः इति, अयं पुरो दृश्यमानः यः पिण्डः तस्य पिण्डस्य अभिधानं किमिति जिज्ञासायां केनचित् जनेन उच्यते अस्य पिण्डस्य अभिधानं देवदत्तः इति। तत्र व्यधिकरणप्रयोगात् अविधानात् अविधेयस्य भेदः व्यपदिश्यते, भेदः व्यवह्रियते। अविधेयात् षष्ठी अभिधानाच्च प्रथमा विभक्तिः भवति। अविधेयात् षष्ठी अभिधानाच्च प्रथमा विभक्तिः। यथा उदाहरणं दत्तम् अस्माभिः ऊयः प्रगृह्यमिति। इदानीम् अन्यः अपि कश्चन विचारः वर्तते। अत्र एक व्याकरणे एकः पक्षः वर्तते जातिसंज्ञा पक्षः, एकश्च पक्षः वर्तते व्यक्तिसंज्ञा पक्षः। तत्र जातिसंज्ञा पक्षे किं मूलं, व्यक्तिसंज्ञा पक्षे किं मूलम्, इदमपि प्रतिपादनीयं वर्तते, अयमपि विषयः उपस्थापनीयः वर्तते। यतोहि सः विषयः अत्र आगतः एव। संज्ञिपदेन कस्य ग्रहणं, जातेः अथवा तदतिरिक्तस्य वा। यान् पूर्वी अस्माभिः कल्प्यते स्वरूपेण अर्थवत्वं यद्वाक्यमुच्यते तत्र स्वरूपं किमस्ति, तन्निष्ठान् पूर्वी एव। तो सा च आनुपूर्वी जाति भवति न वा, जातिपदेन तस्याः आनुपूर्व्याः ग्रहणं भवति न वा, जातिपदेन तस्याः व्यवहारः भवति न वा इत्यपि वक्तव्यम्। अतः पूर्वमहं जातिपक्षे जातिसंज्ञापक्षे किं मूलं, व्यक्तिसंज्ञापक्षस्य किं मूलमिति अहमिदानीं विवेचयामि प्रसंगवशात्। तत्र कारणं स्वमरूपं शब्दस्य संज्ञा, स्वमरूपं शब्दस्य शब्दसंज्ञा इति सूत्रमेव। स्वं रूपं शब्दस्य शब्दसंज्ञा, शब्दस्य अशब्दसंज्ञा, अशब्दसंज्ञा इति तु प्रतिषेधवचनं। स्वं रूपं शब्दस्य इति पदत्रयम्। तत्र शब्दस्य इति पृथक्कृत्य स्वमरूपमिति, स्वमरूपमिति पदद्वये स्वमित्यनेन व्यक्तिः गृह्यते, रूपमित्यनेन च सामान्यम् अर्थात् जातिः गृह्यते। स्वमरूपमित्यस्मिन् सूत्रे स्वमपदेन व्यक्तेः ग्रहणं, रूपमित्यनेन च जातेः ग्रहणम्। एवं सति तत्र शब्दस्य इति षष्ठ्यन्तं वर्तते। अतः शब्दस्य रूपम् उद्दिश्य रूपपदेन जाते ग्रहणं, तो शब्दस्य रूपम् उद्दिश्य अर्थात जातिम् उद्दिश्य
व्यक्ति संज्ञा विधीयते। रूपम उद्दिश्य स्वम संज्ञा इति शब्दस्य रूपम उद्दिश्य स्वम संज्ञा अर्थात व्यक्ति संज्ञा एवं रीत्या यदा व्याख्यानं क्रियते तदा व्यक्ति संज्ञा पक्षः संज्ञा व्यक्ति संगिनी भवति जाति इति पक्षः आयाति। यदा तु शब्दस्य स्वम उद्दिश्य स्वम अर्थात स्वम पदेन व्यक्तेः ग्रहणं तो स्वम उद्दिश्य रूपम अर्थात सामान्यं संज्ञा विवक्ष्यते तदा जाति संज्ञा व्यक्ति संगिनी इति पक्षः फलति। एवं सति जाति संज्ञा पक्षः इत्येकः पक्षः व्यक्ति संज्ञा पक्षः इति द्वितीयः पक्षः एतस्मादेव सूत्रात् व्यक्तः भवति। एवमेव अत्र मया कपोलकल्पना न वर्तते। कैयटेन उक्तं व्यक्तेः सामान्यं संज्ञा सामान्यस्य वा व्यक्तिः व्याख्याने कामाचारः यथेच्छा अर्थात यदि स्वम उद्दिश्य रूपम विधीयते अथवा रूपम उद्दिश्य स्वम विधीयते कामाचारः। तो रूपम उद्दिश्य यदा स्वम विधीयते तदा व्यक्ति संज्ञा यदा स्वम उद्दिश्य रूपम विधीयते तदा जाति संज्ञा इति। अतः जाति संज्ञा पक्षः व्यक्ति संज्ञा पक्षः इति पक्षद्वयं व्याकरण शास्त्रे विद्यते इति। एवं रीत्या संज्ञा संगिनोः अभेदः अपि स्वीकर्तव्यः एव भवति। अन्यथा सर्वत्र षष्ठी एव भविष्यति प्रथमा कुत्रापि न भविष्यति। अत्र हि व्यक्ति संज्ञावादिनां कः आशयः जाति संज्ञावादिनां कः आशयः किंच प्रमाणं यत् जाति संज्ञा पक्षः व्यक्ति संज्ञा पक्षः इत्यत्र तु प्रमाणम् उक्तं मया, किन्तु जातिवादिनां कः आशयः व्यक्तिवादिनां कः आशयः इत्यादि सर्वं विवेचितं वर्तते अस्याः कारिकायाः वृत्तौ। यदा भर्तृहरिः अस्याः कारिकायाः व्याख्यानं कृतं स्वयमेव तदा वृत्तिग्रन्थे सर्वोऽपि अयं पक्षः उपस्थापितः। अत्र तु कदा प्रथमा संज्ञाबोधकात् शब्दात् कदा प्रथमा संज्ञिबोधकात् पदाच्च कदा प्रथमा उभयोः समान विभक्तिकत्वं कदा विभिन्न विभक्तिकत् वैयधिकरण्यञ्च कदा इत्येव प्रतिपादनीयमासीत्। यस्य उपस्थापनम् अस्माभिः कृतं। पुनः यदा सः विषयः आगमिष्यति अग्रिमासु कारिकासु तदा तद्कारिका माध्यमेन तस्य विषयस्य यथा समय प्रतिपादनं भविष्यत्येव। तावत् भवतां समेषां धन्यवादाः। अद्य अहम् अत्रैव विरमामि, यतोहि अनुदिनं कारिकाद्वयस्य व्याख्यानं कर्तव्यं। कारिकायाः यत् तात्पर्यं भवति, यत् तात्पर्यम् उद्दिश्य कारिका लिखिता वर्तते, तस्यैव तात्पर्यस्य प्रतिपादनं कर्तव्यं। यदि बहिर्भूतः यः विषयः प्रकारान्तरेण समागतः यः विषयः स्मरणेन उपस्थितः यः विषयः यदि तेषां समेषां विषयाणां प्रतिपादनं भविष्यति चेत् भवति वा कश्चन जनः करोति चेत्
तदा विषयांतरं भवति। अतः मूलमाधृत्य मूलमादाय एव व्याख्यानं कर्तव्यमिति मदीयः विचारः। अतः कारिकायाः किं तात्पर्यं, किमर्थं भर्तृहरिः इमां कारिकाम् उक्तवान् इति मया प्रतिपादितम्। अन्ते अहं ये अत्र गणे इदानीं संयुक्ताः सन्ति तेषां समेषाम् अहं हृदयेन कार्तज्ञं बिभर्मि, अथ च पौनः पुण्येन स्वागतमपि करोमि। अग्रिमे सप्ताहे अहं पुनः पाठे न भविष्यामि। अग्रिमे सप्ताहे अहं पुनः नैव पाठयिष्यामि। अस्ति किञ्चित् कार्यम्, अतः सूचनां ददामि। तदनन्तरं पुनः पूर्ववत् नैरन्तर्येण पाठः भविष्यति इत्यत्र यदि भगवत्याः जगदम्बायाः पराम्बायाः कृपा भविष्यति। यतोहि भविष्यं नाहं भविष्यं जानामि, किन्तु इदानीं यद् दृश्यते यद् अग्रिमः यः सप्ताहः तं सप्ताहं विहाय नैरन्तर्येण पाठः भविष्यति इति इदानीं कल्पयामि। अग्रे हनुमतः कृपा, भगवत्याः कृपा। धन्यवादाः। नमो नमः।